कृष्ण परमात्मने नमः। श्रीमद्भगवद्गीता अथ द्वादशोऽध्यायः भक्तियोगः। अर्जुन उवाच एवं सततयुक्ताये भक्ताः स्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्यायुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमा मताः। एत्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचरं ध्रुवं साम्यमेन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्रान्तुवन्ति मामेव सर्वभूतहिते रताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि दुःखं देहवद्भिन्नवाप्यते ते तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते। क्लेशोऽधिकतरस्तेषां तेषामहं समुद्धृता मृत्युसंसारसागरात् पवामि न चिरात् पार्थ मय्यावेशितचेतसाम्। देवामनादस्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वं न संशयः। अथ एतदप्यसक्तोषि मादातुं न शक्नोषि वै स्थिरम् अभ्यासयोगेन ततो मामि चाप्तुं धनञ्जय। अभ्यासेऽप्यसमर्थोषि मत्कर्म परमो भक्तिमवाप्स्यसि। अभ्यासेऽप्यसमर्थोषि कर्तुं मद्योगमाश्रितः।